शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यदोऽन्वयादितरदच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्मकृताय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतभिः शुश्रूषभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुकाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतकृतयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेघमध्यात्मदत्तिपितदीर्षितां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लक्षयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यारावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्दं न विदुःसुर असुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम भूतैर्महद्भिर्य इमा पुरो विभो निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् भजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहे बदवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः अद विंशतितमोऽध्यायः श्रीशुक उवाच अद परं प्लक्षादीनां प्रमाणलक्षणसंस्थानदो वर्षविभाग उपवर्ण्यते जम्बूद्वीपोऽयं यावत् प्रमाणविस्तारस्तावता क्षारोदद्दिना परिवेष्टितो यदा मेरुर्जम्बुवादेखेन लवणोद्यदिरपि तदो द्विगुणविशालेन प्लक्षाख्येन परिक्षिप्तो यथा परिखाबाह्योपवनेन प्लक्षो जाम्बुप्रमाणो द्वीपाख्याकरो हिरण्मय उदितो यत्राग्निरुपास्ते सप्तजिह्व तस्याधिपतिः प्रियव्रतात्मज इद्मजिह्वया स्वं दीपं सप्तवर्षाणि विभज्य सप्तवर्षाणामभ्य आत्मजेभ्य आकलय्य स्वयमात्मयोगेनोपरराम शिवं यवसं सुभद्रं शान्तं क्षेमम् अमृतम् अयन् इति वर्षाणि तेषु गिरिया नद्यश्च सप्तवाभिज्ञाताः मणिकूडो वज्रकूड इन्द्रसेनो ज्योतिष्मान् सुपर्णो हिरण्यष्टीवो मेघमाला इति सेतुशैलाः अरुणास्मरणाग्निगीरसि सावित्री सुप्रभाता ऋदम्बरा सत्यम्बरा इति महानद्यः यासां जलोपस्पर्शन विदूतरजस्मतसो हंसपतं गोर्ध्वायन सत्याङ्गसंज्ञाश्चत्वारो वर्णाः सहस्रयायुषो विबुद्धोपम सन्दर्शन प्रजनानाः स्वर्गद्वारं त्रय्या विद्यया भगवन्तं त्रयीमयं सूर्यम् आत्मानं यजन्ते प्रत्नस्य विष्णोरूपं यत्सत्यस्यर्थस्य ब्रह्मणः अमृतस्य च मृदोश्च सूर्यमात्मानम् इहीति प्लक्षादिषु पञ्चसु पुरा पुरुषाणामायुर्इन्द्रियो मोजः सहोबलं बुद्धिर्विक्रम इति च सर्वेषाम् औत्पत्तिः सिद्धिरविशेषेण वर्तते प्लक्षः स्वसमानेक्षुरसोदेनावृतो यदा तदा द्वीपो अपि शाल्मलो द्विगुणविशालः समानेन सुरादेनावृतपरिवृदन्ते यत्र वैष्मा शाल्मली प्लक्षयामा यस्यां वावकिल निलयमाहुर्भगवतश्चन्दः स्तुतः पदत्रिराजस्य साद्विहतूयते उपलक्ष्यते
त्वद्विपादिपतिः प्रियव्रतात्मजो यज्ञबाहुः स्वसुतेभ्यः सप्तभ्यः तन्नामानि सप्तवर्षाणि व्यभजत्सुरोजनं सौम्यनस्यं रमणकं देववर्षं परिभद्राम् आप्यानम् अविज्ञानतमिति तेषु वर्षानन्द्रो नद्यश्च सप्त वै अभिज्ञाताः स्वरस्सः शतशृङ्गो वामदेव कुन्दो मुकुन्दः पुष्पवर्षः सहस्रश्रुतिरिति अनुमतिः सीनिवाली सरस्वती कुकुरजनी नन्दाराकेति तद्वर्षपुरुषाका श्रुतद्धर वीर्यद्धर वसुन्धरेशन्दरसज्ञा भगवन्तं वेदमयं सोममात्मानं वेदेन यजन्ते स्वगोभिः विभजन् कृष्णशुक्लयोः प्रजानां सर्वासां राजान्तः सोमो न आस्तत्त्वयि एवं सुरोदात् बहिस्तद्विगुणक समानेनावृतो कृतोदेन यदा पूर्वक कुशद्वीपो यस्मिन् कुशस्तम्भो देवकृतस्तप्तदीपाख्याकरो ज्वलन इवापरक स्वशस्परोचिषा दिशो विराजयति तद्विपपति प्रय्यवरदो राजन् हिरण्यरीता नाम स्वं द्वीपं सप्तभ्य स्वपुत्रेभ्यो यदा भागं विभज्य स्वयं तब आतिष्ठत वसुवसुधानदृढरुजिनाभिगुप्तस्तुत्यव्रत विविक्तवामदेवनामभ्यः तेषां वर्षेषु सीमागिरयो नद्यश्चाभिज्ञाताः सप्त सप्तैव चक्रश्चतुर्शृङ्गः कपिलश्चित्रकूटो देवानीग ऊर्ध्वरोमा द्रविण इति रसकुल्या मधुकुल्या मित्रविन्दा श्रुतविन्दा देवगर्भा कृतच्युता मन्द्रमालेति यासाम्भयोभिः कुशद्वीपौकसः कुशलकोविदाभियुक्त कुळङ्क संज्ञा भगवन्तं जातवेदस्वरूपणं कर्मकौशलेन यजन्ते परस्य ब्रह्मण साक्षात् जातवेदोऽसि ह्यव्यवाड् देवानां पुरुषाङ्गानां यज्ञेन पुरुषं यजेति तदा क्रतोदात् बहिः क्रौञ्चदीपो गुणद्विगुणा स्वामेनेन शिशिरोदेन परिद उपक्लुप्तो विवृतो यदा कुशद्वीपो कृतोदेन यस्मिन् क्रौञ्चो नाम पर्वतरजो द्वीपनाम निवर्तक आस्ते योऽसौ गुहप्रकरणोन्मिद निदम्बकुञ्जोऽभिक्षीरोदेनासीच्यमानो भगवतो वरुणेनाभिगुप्तो विभयो बभूव तस्मिन्नभिप्रय्यव्रता कृतपृष्ठो नामाधिपतिः स्वे दीपे वर्षाणि सप्त विभज्य तेषु पुत्रनामसु सप्तगती दादान् वर्षपाणि सेव्य स्वयं भगवान् भगवतः परमकल्याण यशस् आत्मभूतस्य हरे चरणारविन्दमुपजागाम आमो मधुरुको मेघपृष्ठः सुधामा भ्राजिष्ठो लोहितार्णो वनस्पतिरिति कृतपुष्टः सुधास्तेषां वर्षगिरयः सप्त सप्तैव नद्यश्चाभिख्याताः शुक्लो वर्धमानो भोजन उपबर्हिणो नन्दो नन्दनः सर्वतो भद्र इति अभया अमृतखौका आर्यका तीर्थवती वृत्तिरूपवती पवित्रवती शुक्लेति यासामम्भः पवित्रममलमुपयज्ञुञ्जानाः पुरुष ऋषभद्रविणभेद संज्ञा वर्षपुरुषा आपोमयं देवमवां पूर्णनाञ्जिलिना यजन्ते आपपुरुषवीर्याः स्तपुन्नन्दिर्भुर्भुवत्सुभः तान पुनीदामी वक्निः स्पर्शशादात्मना भुव इति एवं पुरस्तात् क्षीरोदात् परिद उपवेशितः शाकद्वीपोद्वाङ्कृतश्लक्षणयोजनामायः समानेन च दधिमन्दोदेन परिदो यस्मिन् शागो नाम महीरुकः स्वक्षेत्रव्यपदेशको यस्य क महासुरभिगन्धस्तं द्विपमनुवासयति तस्याभिप्रय्यवरद एवाधिपतिर्नाम्ना मेधातिथिः सोऽभिविभज्य सप्तवर्षाणि पुत्रनामानि तेषु स्वात्मजान् पुरोजवमनोजवपपान धूम्रानीकचित्ररेफ बहुरूप विश्वदारसंज्ञादिदाप्याधिपदीन् स्वयं भगवत्यनन्द आवेशितमधिस्तपोवनं प्रविशेष एतेषां वर्षमर्यादागिरयो नद्यश्च सप्त सप्तैव ईशान उरुं शृङ्गो बलभद्रः शतकेसर सहस्रस्तोत्रादेवपालो महानस इति अनको युर्धा उभयस्पृष्टिरपराजिता पञ्चपदी सहस्रसुधिर्निजधृतिरिति
तद्वर्ष पुरुषा हृदव्रत सत्यव्रत दानव्रतानुव्रत नामानो भगवन्तं वायुवात्मकं प्राणायाम विदुतरजस्तमसः परमसमाधिना यजन्ते अन्धप्रविश्य भूतानि यो बिभर्त्यात्मकेतुभिः अन्तर्यामीश्वरः साक्षात् पादुनो यद्वशे स्फुटम् एवमेव दधिमन्दोदात् परदः पुष्करद्वीपस्तदोद्विगुणायामः समन्दद उपकल्पितः समानेन स्वादूदकेन समुद्रेण बहिरावृतो यस्मिन् बृहत् पुष्करं ज्वलनशिखामलनकनकपत्रायुधायुधं भगवतः कमलासनस्याद्यासनं परिकल्पितं तद्वीपमध्ये मानसोत्तरनामैक एवावाचीन पराचीन वर्षयोर्मर्यादाचलो अयुधयोजनोच्छ्रायायामो यत्र तु यदश्रुषु दिक्षुश्चत्वारि पुरा लोकपालानि इन्द्राणीनां यदुपरिष्टात् सूर्यरथस्य मेरुं परिभ्रमतः संवत्सरात्मकं चक्रं देवानामहारो होरात्राभ्यां परिभ्रमति तद्विपस्याप्यधिपति प्रयव्रता विहितो होत्रो नामैतस्यात्मजौ रमणकदाधनिकामानौ वर्षपति नियुज्य स स्वयं पूर्वजवद्भगवल् कर्मशील एवास्ते तद्वर्ष पुरुषा भगवन्तं ब्रह्मरूपिणां सकर्मणेन कर्मणाराधनन्दीयं चोदाहरन्ति यत्तत्कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनोर्चयेत् एकान्तमद्वयं शान्तं तस्मै भगवते नम इति ऋषिरुवाच ततः परस्तल्लागोलालोकम् अचलो लोकालोकयोऽन्तराळे परिद उपक्षिप्तः यावन्मानसोत्तरमेर्वोदन्दं तावतीं भूमिकाञ्चनन्या आदर्शदलोपमा यस्यां प्रकटः पदार्थो न कथञ्चित् पुनः प्रत्युपलभ्यते तस्मात् सर्वसत्त्वपरिहृतासीत् लोकालोक इति समाख्या यद् यानम् अचलेन लोकलोकस्य अन्तर्वर्तिना अवस्थाप्यते स लोकत्रयान्ते परित ईश्वरेण विहितो यस्मात् सूर्यादीनां ध्रुवापवर्गाणां ज्योतिर्गणानां गभस्तयोर्वाजीनां स्त्रीं लोकान् अवितान्वन्ना न कदाचित् पराचीना भवितु उत्सहन्ते तावदुन्नहया नायामः एतावलोकविन्यासो मानलक्षणसंस्थाभिर्विचिन्तितकविभिः सदुपश्चाशत्कोटिगणितस्य भूगोळस्य तुरीयभागोऽयं लोकालोकाचलः तदुपरिष्टचदलस्पष्टाश्वासात्मयोनियाम् अखिलजगद्गुरुणा निधिविशेषयाद्विरेद तपय ऋषभः पुष्करचूडो वामन अपराजित इति सकललोकस्थितिहेतवः तेषां स्वविभूतीनां लोकपालानां च विविध वीर्योपव्याहणाय भगवान् परममहापुरुषो महाविभूतिपतिरन्ध्यरन्यात्मनो विशुद्धसत्त्वं धर्मज्ञानवैराग्यैश्वर्यादृष्टमहासिद्ध्युपलक्षणं विश्वक्सेनादिभिः स्वपार्षदप्रवरैः परिवारितो निजवरायुधोपशोभितैः निजभुजदण्डैः सन्धारयमाणस्तस्मिन् गिरिवरे समन्दात् सकललोकस्वस्थय आस्ते आकल्पमेवं वेषं गद एष भगवानात्मन योगमायया विरचित विविध लोकयात्रा गोपीतायेत्यर्थः योऽन्तर्विस्तार एतेन ह्यलोक परिमाणं च विख्यातं यद् बहिर्लोकालोकाचलात् ततः परस्ताद्योगेनेश्वरगतिं विशुद्धाम् उदाहरन्ति अण्डमध्यगतः सूर्यो द्यावाद्भूयो मनन्त्यरं सूर्याण्डगोळयोर्मध्ये कोड्यस्युपञ्चविंशतिः मृदेश एष एतस्मिन् यदभूतदो मार्तण्ड इति व्यपदेशः हिरण्यगर्भ इति यद्धेर् सूर्येण हि विभिजन्ते दिशः कं दौर्मही विधिभा स्वर्गापवर्गौ नरक रसौकांसी च सर्वशः रे देवदीर्यं मनुष्याणां सरीसृवः सवीरुदां सर्वजीवनिकायानां सूर्याम् आत्मा दृगुश्वर्य इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे भुवनकोशवर्णने समुद्रवर्षसन्निवेश परिमाणलक्षणो 20तमोऽध्यायः। थैंक यू।